आज आप हनुमान जी के 11 मुखी हनुमान कवच को 11 बार श्रवण करने जा रहे हैं। इस दिव्य कवच का नित्य पाठ और श्रवण करने से बड़ी बाधा समाप्त हो जाती है, शत्रु नाश होता है, प्रेत तंत्र, टोना टोटका और रोग दोष सभी प्रकार की व्याधियों से हमेशा के लिए छुटकारा मिलता है। यह कवच हनुमान जी की शक्ति और कृपा का प्रतीक है। इसे सुनने और ग्रहण करने से आपके जीवन के सभी संकट समाप्त हो जाते हैं। तो आइए पूरे विश्वास और श्रद्धा के साथ इस 11 मुखी हनुमान कवच का श्रवण करें और संकटों का नाश करें। जय श्री राम। एकादशमुख हनुमत् कवचम् लोपामुद्रोवाच कुम्भोद्भव दया सिन्धो श्रुतं हनुमतः प्रभो यन्त्रमन्त्रादिकं सर्वं तन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितो मुत्सहे कवचं वायुपुत्रस्य एकादशमुखात्मनः इत्येवं वचनं श्रुत्वा प्रियाया प्रश्रयान्वितं वक्तुं प्रचक्रमेत्र लोपामुद्रां प्रति प्रभु अगस्त उवाच नमस्कृत्वा रामदूतं हनुमन्तं महामतिं ब्रह्म प्रोक्तं तु कवचं शृणु सुन्दरि सादरात् सनन्दनाय च महाचतुराननभासितं कवचं कामदं दिव्यं रक्षाकुलनिबर्हणं सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ॐ अस्य श्री कवचस्यैकादशवक्त्रस्य धीमतः हनुमत्कवच मन्त्रस्य सनन्दन ऋषिः स्मृतः प्रसन्नात्मा हनुमांश्च देवतात्र प्रकीर्तिता छन्दो अनुष्टुप् समाख्यातं बीजं वायुसुतस्तथा मुखात्र प्राणशक्तिश्च विनियोगः प्रकीर्तितः सर्वकामार्थसिद्ध्यर्थे जप एव मुदीरये स्फ्रें बीजशक्तिधृक् पातु शिरो मे पवनात्मजः इति अङ्गुष्ठाभ्यां नमः। क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः इति तर्जनीभ्यां नमः। ॐ छं बीजरूपी करणौ मे सीताशोकविनाशनः इति मध्यमाभ्यां नमः। ॐ बं बीजर्थश्च कण्ठं मे अक्षय क्षयकारकः इति कनिष्ठिकाभ्यां नमः। कवचम् ॐ बं बीजकीर्तितः पातु बाहु मे चाञ्जनीषुतः। ॐ ह्रां बीजं राक्षसेन्द्रस्य दर्पः पातु चोदरा। सौं बीजमयो मध्यं मे पातु लङ्काभिदायकः। ह्रीं बीजधरो गुह्यं मे पातु देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरु मे वार्धिलङ्घनः। सुग्रीव सचिवः पातु जानुनी मे मनोजवः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रो मा आग्नेयां क्षत्रियान्तकृत। दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः। वारुण्यां दिशि मामभ्यात् खगभक्त्रो हरीश्वरः। वायव्यां भैरवमुखः कौबेर्यां पातु मे सदा। क्रीडास्यः पातु मां नित्यं सौम्यरूपी महाभुजः। एकादशमुखस्यैतद् दिव्यं वै कीर्तितं मया रक्षोघ्नं कामदं सौम्यं सर्वसम्पदविधायकं पुत्रदं धनदं चोग्रं शत्रुसम्पत्तिमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्। एतद् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते। 40 सहस्राणि पठेत् श्रद्धात्मना नरः। एकवारं पठेन्नित्यं कवचं सिद्धिदं महत्। द्विवारं वा त्रिवारं वा पठेदायुष्यमाप्नुयात्। प्रमादेकादशादेव मावर्तन कृतात् सुधीः। वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः। यं यं चिन्तयते कामं प्राप्नोति पूरुषः। ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत्। इत्येवमुक्त्वा कवचं महर्षेस्तूष्णीं बभूवे। इन्दुमुखीं निरीक्ष संहृष्टचित्तापि तदा तदीय पादौ ननामातिमुदा स्वभर्तुः। एकादशमुख हनुमत्कवचं सम्पूर्णम्। ॐ हनु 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 हनुमते नमः। एकादशमुख हनुमत्कवचं। लोपामुद्रोवाच। कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः प्रभो यन्त्रमन्त्रादिकं सर्वं तन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितो मुत्सहे कवचं वायुपुत्रस्य एकादशमुखात्मनः। इत्येवं वचनं श्रुत्वा प्रियाया प्रश्रयान्वितं वक्तुं प्रचक्रमेत्र लोपामुद्रां प्रति प्रभु। अगस्त उवाच। नमस्कृत्वा रामदूतं हनुमन्तं महामतिं ब्रह्म प्रोक्तं तु कवचं शृणु सुन्दरि सादरात्। सनन्दनाय च महाचतुराननभासितं कवचं कामदं दिव्यं रक्षाकुलनिबर्हणं सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ॐ अस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्कवचमन्त्रस्य सनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमांश्च देवतात्र प्रकीर्तिता। छन्दो अनुष्टुप् समाख्यातं बीजं वायुसुतस्तथा मुखात्र प्राणशक्तिश्च विनियोगः प्रकीर्तितः। सर्वकामार्थसिद्ध्यर्थे जप एव मुदीरये ह्रीं बीजशक्तिधृक् पातु शिरो मे पवनात्मजः इति अङ्गुष्ठाभ्यां नमः। क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः इति तर्जनीभ्यां नमः। ॐ छं बीजरूपी करणौ मे सीताशोकविनाशनः इति मध्यमाभ्यां नमः। ॐ बं बीजर्थश्च कण्ठं मे अक्षय क्षयकारकः इति कनिष्ठिकाभ्यां नमः। कवचम् ॐ बं बीजकीर्तितः पातु बाहु मे चाञ्जनीषुतः। ॐ ह्रां बीजं राक्षसेन्द्रस्य दर्पः पातु चोदरा। सौं बीजमयो मध्यं मे पातु लङ्काभिदायकः। ह्रीं बीजधरो गुह्यं मे पातु देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरु मे वार्धिलङ्घनः। सुग्रीव सचिवः पातु जानुनी मे मनोजवः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रो मा चाग्नेयां क्षत्रियान्तकृत। दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः। वारुण्यां दिशि मामभ्यात् खगभक्त्रो हरीश्वरः। वायव्यां भैरवमुखः कौबेर्यां पातु मे सदा। क्रीडास्यः पातु मां नित्यं सौम्यरूपी महाभुजः। एकादशमुखस्यैतद् दिव्यं वै कीर्तितं मया। रक्षोघ्नं कामदं सौम्यं सर्वसम्पदविधायकं पुत्रदं धनदं चोग्रं शत्रुसम्पत्तिमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्। एतद् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते। 40 सहस्राणि पठेत् श्रद्धात्मना नरः। एकवारं पठेन्नित्यं कवचं सिद्धिदं महत्। द्विवारं वा त्रिवारं वा पठेदायुष्यमाप्नुयात्। प्रमादेकादशादेव मावर्तनकृतात् सुधीः। वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः। यं यं चिन्तयते कामं प्राप्नोति पूरुषः। ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत्। इत्येवमुक्त्वा कवचं महर्षेस्तूष्णी बभूवेन्दुमुखीं निरीक्ष संहृष्टचित्तापि तदा तदीय पादौ ननामातिमुदा स्वभर्तुः। एकादशमुख हनुमत्कवचं सम्पूर्णम्। ॐ हनु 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 हनुमते नमः। एकादशमुख हनुमत्कवचं। लोपामुद्रोवाच। कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः प्रभो यन्त्रमन्त्रादिकं सर्वं तन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितो मुत्सहे कवचं वायुपुत्रस्य एकादशमुखात्मनः। महात्मनः। इत्येवं वचनं श्रुत्वा प्रियाया प्रश्रयान्वितं वक्तुं प्रचक्रमेत्र लोपामुद्रां प्रति प्रभु। अगस्त उवाच नमस्कृत्वा रामदूतं हनुमन्तं महामतिं ब्रह्म प्रोक्तं तु कवचं शृणु सुन्दरि सादरात्। सनन्दनाय च महाचतुरानन भासितं कवचं कामदं दिव्यं रक्षाकुलनिबर्हणं सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ॐ अस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्कवचमन्त्रस्य सनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमांश्च देवतात्र प्रकीर्तिता। छन्दो अनुष्टुप् समाख्यातं बीजं वायुसुतस्तथा मुखात्र प्राणशक्तिश्च विनियोगः प्रकीर्तितः। सर्वकामार्थसिद्ध्यर्थे जप एव मुदीरये। स्फ्रें बीजशक्तिधृक् पातु शिरो मे पवनात्मजः इति अङ्गुष्ठाभ्यां नमः। क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः इति तर्जनीभ्यां नमः। ॐ छं बीजरूपी करणौ मे सीताशोकविनाशनः इति मध्यमाभ्यां नमः। ॐ बं बीजर्थश्च कण्ठं मे अक्षय क्षयकारकः इति कनिष्ठिकाभ्यां नमः। कवचम् ॐ बं बीजकीर्तितः पातु बाहु मे चाञ्जनीषुतः। ॐ ह्रां बीजं राक्षेन्द्रस्य दर्पः पातु चोदरा। सौं बीजमयो मध्यं मे पातु लङ्का विदायकः। ह्रीं बीजधरो गुह्यं मे पातु देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरु मे वार्धिलङ्घनः। सुग्रीव सचिवः पातु जानुनी मे मनोजवः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रो मा चाग्नेयां क्षत्रियान्तकृत। दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः। वारुण्यां दिशि मामभ्यात् खगभक्त्रो हरीश्वरः। वायव्यां भैरवमुखः कौबेर्यां पातु मे सदा। क्रीडास्यः पातु मां नित्यं सौम्यरूपी महाभुजः। एकादशमुखस्यैतद् दिव्यं वै कीर्तितं मया। रक्षोघ्नं कामदं सौम्यं सर्वसम्पदविधायकं। पुत्रदं धनदं चोग्रं शत्रुसम्पत्तिमर्दनं। स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्। एतद् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते। 40 सहस्राणि पठेत् श्रद्धात्मना नरः। एकवारं पठेन्नित्यं कवचं सिद्धिदं महत्। द्विवारं वा त्रिवारं वा पठेदायुष्यमाप्नुयात्। प्रमादेकादशादेव मावर्तन कृतात् सुधीः। वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः। यं यं चिन्तयते कामं प्राप्नोति पूरुषः। ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत्। इत्येवमुक्त्वा कवचं महर्षेस्तूष्णी बभूवेन्दुमुखीं निरीक्ष। संहृष्टचित्तापि तदा तदीय पादौ ननामातिमुदा स्वभर्तुः। एकादशमुख हनुमत्कवचं सम्पूर्णम्। ॐ हनु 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 हनुमते नमः। एकादशमुख हनुमत्कवचं लोपामुद्रोवाच। कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः प्रभो। यन्त्रमन्त्रादिकं सर्वं तन्मुखोदीरितं मया। दयां कुरु मयि प्राणनाथ वेदितो मुत्सहे। कवचं वायुपुत्रस्य एकादशमुखात्मनः। इत्येवं वचनं श्रुत्वा प्रियाया प्रश्रयान्वितं वक्तुं प्रचक्रमेत्र लोपामुद्रां प्रति प्रभु। अगस्त उवाच नमस्कृत्वा रामदूतं हनुमन्तं महामतिं। ब्रह्म प्रोक्तं तु कवचं शृणु सुन्दरि सादरात्। सनन्दनाय च महाचतुरानन भासितं कवचं कामदं दिव्यं रक्षाकुलनिबर्हणं। सर्वसम्पत्प्रदं। सम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ॐ अस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्कवचमन्त्रस्य सनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमांश्च देवतात्र प्रकीर्तिता। छन्दो अनुष्टुप् समाख्यातं बीजं वायुसुतस्तथा। मुखात्र प्राणशक्तिश्च विनियोगः प्रकीर्तितः। सर्वकामार्थसिद्ध्यर्थे जप एव मुदीरयेत्। ह्रीं बीजशक्तिधृक् पातु शिरो मे पवनात्मजः इति अङ्गुष्ठाभ्यां नमः। क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः इति तर्जनीभ्यां नमः। ॐ छं बीजरूपी करणौ मे सीताशोकविनाशनः इति मध्यमाभ्यां नमः। ॐ बं बीजर्थश्च कण्ठं मे अक्षय क्षयकारकः इति कनिष्ठिकाभ्यां नमः। कवचम् ॐ बं बीजकीर्तितः पातु बाहु मे चाञ्जनीषुतः। ॐ ह्रां बीजं राक्षेन्द्रस्य दर्पः पातु चोदरा। सौं बीजमयो मध्यं मे पातु लङ्काभिदायकः। ह्रीं बीजधरो गुह्यं मे पातु देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरु मे वार्धिलङ्घनः। सुग्रीव सचिवः पातु जानुनी मे मनोजवः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रो मा चाग्नेयां क्षत्रियान्तकृत। दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः। वारुण्यां दिशि मामभ्या खगभक्त्रो हरीश्वरः। वायव्यां भैरवमुखः कौबेर्यां पातु मे सदा। क्रीडास्यः पातु मां नित्यं सौम्यरूपी महाभुजः। एकादशमुखस्यैतद् दिव्यं वै कीर्तितं मया। रक्षोघ्नं कामदं सौम्यं सर्वसम्पदविधायकं। पुत्रदं धनदं चोग्रं शत्रुसम्पत्तिमर्दनं। स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्। एतद् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते। 40 सहस्राणि पठेत् श्रद्धात्मना नरः। एकवारं पठेन्नित्यं कवचं सिद्धिदं महत्। द्विवारं वा त्रिवारं वा पठेदायुष्यमाप्नुयात्। प्रमादेकादशादेव मावर्तन कृतात् सुधीः। वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः। यं यं चिन्तयते कामं प्राप्नोति पुरुषः। ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत्। इत्येव मुक्त्वा कवचं महर्षेस्तूष्णी बभूवेन्दुमुखीं निरीक्ष। संहृष्टचित्तापि तदा तदीय पादौ ननामातिमुदा श्वभर्तुः। एकादशमुख हनुमत्कवचं सम्पूर्णम्। ॐ हनु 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 हनुमते नमः। एकादशमुख हनुमत्कवचं लोपामुद्रोवाच। कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः प्रभो। यन्त्रमन्त्रादिकं सर्वं तन्मुखोदीरितं मया। दयां कुरु मयि प्राणनाथ वेदितो मुत्सहे। कवचं वायुपुत्रस्य एकादशमुखात्मनः। इत्येवं वचनं श्रुत्वा प्रियाया प्रश्रयान्वितं वक्तुं प्रचक्रमेत्र लोपामुद्रां प्रति प्रभु। अगस्त उवाच। नमस्कृत्वा रामदूतं हनुमन्तं महामतिं। ब्रह्म प्रोक्तं तु कवचं शृणु सुन्दरि सादरात्। सनन्दनाय च महाचतुरानन भासितं कवचं कामदं दिव्यं रक्षाकुलनिबर्हणं। सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ॐ अस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्कवचमन्त्रस्य सनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमांश्च देवतात्र प्रकीर्तिता। छन्दो अनुष्टुप् समाख्यातं बीजं वायुसुतस्तथा। मुखात्र प्राणशक्तिश्च विनियोगः प्रकीर्तितः। सर्वकामार्थसिद्ध्यर्थे जप एव मुदीरयेत्। ह्रीं बीजशक्तिधृक् पातु शिरो मे पवनात्मजः इति अङ्गुष्ठाभ्यां नमः। स्वाहा। ग्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः इति तर्जनीभ्यां नमः। ॐ छं बीजरूपी करणौ मे सीताशोकविनाशनः इति मध्यमाभ्यां नमः। ॐ बं बीजर्थश्च कण्ठं मे अक्षय क्षयकारकः इति कनिष्ठिकाभ्यां नमः। कवचम् ॐ बं बीजकीर्तितः पातु बाहु मे चाञ्जनीश्रुतः। ॐ ह्रां बीजं राक्षेन्द्रस्य दर्पः पातु चोदरा। सौं बीजमयो मध्यं मे पातु लङ्काभिदायकः। ह्रीं बीजधरो गुह्यं मे पातु देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरु मे वार्धिलङ्घनः। सुग्रीव सचिवः पातु जानुनी मे मनोजवः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रो मा चाग्नेयां क्षत्रियान्तकृत। दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः। वारुण्यां दिशि मामभ्या खगभक्त्रो हरीश्वरः। वायव्यां भैरवमुखः कौबेर्यां पातु मे सदा। क्रीडास्यः पातु मां नित्यं सौम्यरूपी महाभुजः। एकादशमुखस्यैतद् दिव्यं वै कीर्तितं मया। रक्षोघ्नं कामदं सौम्यं सर्वसम्पदविधायकं। पुत्रदं धनदं चोग्रं शत्रुसम्पत्तिमर्दनं। स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्। एतद् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते। 40 सहस्राणि पठेत् श्रद्धात्मना नरः। एकवारं पठेन्नित्यं कवचं सिद्धिदं महत्। द्विवारं वा त्रिवारं वा पठेदायुष्यमाप्नुयात्। प्रमादेकादशादेव मावर्तन कृता सुधीः। वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः। यं यं चिन्तयते कामं प्राप्नोति पूरुषः। ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत्। इत्येवमुक्त्वा कवचं महर्षेस्तूष्णी बभूवेन्दुमुखीं निरीक्ष। संहृष्टचित्तापि तदा तदीय पादौ ननामाति मुदा स्वभर्तुः। एकादशमुख हनुमत्कवचं सम्पूर्णम्। ॐ हनु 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 हनुमते नमः। एकादशमुख हनुमत्कवचं लोपामुद्रोवाच। कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः प्रभो। यन्त्रमन्त्रादिकं सर्वं तन्मुखोदीरितं मया। दयां कुरु मयि प्राणनाथ वेदितो मुत्सहे। कवचं वायुपुत्रस्य एकादशमुखात्मनः। इत्येवं वचनं श्रुत्वा प्रियाया प्रश्रयान्वितं वक्तुं प्रचक्रमेऽत्र लोपामुद्रां प्रति प्रभु। अगस्त उवाच। नमस्कृत्वा रामदूतं हनुमन्तं महामतिं। ब्रह्म प्रोक्तं तु कवचं शृणु सुन्दरि सादरात्। सनन्दनाय च महाचतुराननभासितं कवचं कामदं दिव्यं रक्षाकुलनिबर्हणं। सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ॐ अस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्कवचमन्त्रस्य सनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमांश्च देवतात्र प्रकीर्तिता। छन्दो अनुष्टुप् समाख्यातं बीजं वायुसुतस्तथा। मुखात्र प्राणशक्तिश्च विनियोगः प्रकीर्तितः। सर्वकामार्थसिद्ध्यर्थे जप एव मुदीरये। स्फ्रें बीजशक्तिधृक् पातु शिरो मे पवनात्मजः इति अङ्गुष्ठाभ्यां नमः। क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः इति तर्जनीभ्यां नमः। ॐ छं बीजरूपी करणौ मे सीताशोकविनाशनः इति मध्यमाभ्यां नमः। ॐ बं बीजर्थश्च कण्ठं मे अक्षय क्षयकारकः इति कनिष्ठिकाभ्यां नमः। कवचम् ॐ बं बीजकीर्तितः पातु बाहु मे चाञ्जनीश्रुतः। ॐ ह्रां बीजं राक्षेन्द्रस्य दर्पः पातु चोदरा। सौं बीजमयो मध्यं मे पातु लङ्काभिदायकः। ह्रीं बीज। बीजधरो गुह्यं मे पातु देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरु मे वार्धिलङ्घनः। सुग्रीव सचिवः पातु जानुनी मे मनोजवः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रो मा चाग्नेयां क्षत्रियान्तकृत। दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः। वारुण्यां दिशि मामभ्यात् खगभक्त्रो हरीश्वरः। वायव्यां भैरवमुखः कौबेर्यां पातु मे सदा। क्रीडास्यः पातु मां नित्यं सौम्यरूपी महाभुजः। एकादशमुखस्यैतद् दिव्यं वै कीर्तितं मया। रक्षोघ्नं कामदं सौम्यं सर्वसम्पदविधायकं। पुत्रदं धनदं चोग्रं शत्रुसम्पत्तिमर्दनं। स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्। एतद् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते। 40 सहस्राणि पठेत् श्रद्धात्मना नरः। एकवारं पठेन्नित्यं कवचं सिद्धिदं महत्। द्विवारं वा त्रिवारं वा पठेदायुष्यमाप्नुयात्। प्रमादेकादशादेव मावर्तन कृता सुधीः। वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः। यं यं चिन्तयते कामं प्राप्नोति पूरुषः। ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत्। इत्येवमुक्त्वा कवचं महर्षेस्तूष्णी बभूवेन्दुमुखीं निरीक्ष। संहृष्टचित्तापि तदा तदीय पादौ ननामाति मुदा स्वभर्तुः। एकादशमुख हनुमत्कवचं सम्पूर्णम्। ॐ हनु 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 हनुमते नमः। एकादशमुख हनुमत्कवचं लोपामुद्रोवाच। कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः प्रभो। यन्त्रमन्त्रादिकं सर्वं तन्मुखोदीरितं मया। दयां कुरु मयि प्राणनाथ वेदितो मुत्सहे। कवचं वायुपुत्रस्य एकादशमुखात्मनः। इत्येवं वचनं श्रुत्वा प्रियाया प्रश्रयान्वितं वक्तुं प्रचक्रमेत्र लोपामुद्रां प्रति प्रभु। अगस्त उवाच। नमस्कृत्वा रामदूतं हनुमन्तं महामतिं। ब्रह्म प्रोक्तं तु कवचं शृणु सुन्दरि सादरात्। सनन्दनाय च महाचतुराननभासितं कवचं कामदं दिव्यं रक्षाकुलनिबर्हणं। सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ॐ अस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्कवचमन्त्रस्य सनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमांश्च देवतात्र प्रकीर्तिता। छन्दो अनुष्टुप् समाख्यातं बीजं वायुसुतस्तथा। मुखात्र प्राणशक्तिश्च विनियोगः प्रकीर्तितः। सर्वकामार्थसिद्ध्यर्थे जप एव मुदीरये। स्फ्रें बीजशक्तिधृक् पातु शिरो मे पवनात्मजः। इति अङ्गुष्ठाभ्यां नमः। क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः। इति तर्जनीभ्यां नमः। ॐ छं बीजरूपी करणौ मे सीताशोकविनाशनः। इति मध्यमाभ्यां नमः। ॐ बं बीजर्थश्च कण्ठं मे अक्षय क्षयकारकः। इति कनिष्ठिकाभ्यां नमः। कवचम् ॐ बं बीजकीर्तितः पातु बाहु मे चाञ्जनीश्रुतः। ॐ ह्रां बीजं राक्षेन्द्रस्य दर्पः पातु चोदरा। सौं बीजमयो मध्यं मे पातु लङ्काभिदायकः। ह्रीं बीजधरो गुह्यं मे पातु देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरु मे वार्धिलङ्घनः। सुग्रीव सचिवः पातु जानुनी मे मनोजवः। आपाद। पादमस्तकं पादु रामदूतो महाबलः। पूर्वे वानरवक्त्रो माग्नेयां क्षत्रियान्तकृत दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः। वारुण्यां दिशि मामभ्या खगभक्त्रो हरीश्वरः। वायव्यां भैरवमुखः कौबेर्यां पातु मे सदा। क्रीडास्यः पातु मां नित्यं सौम्यरूपी महाभुजः। एकादशमुखस्यैतद् दिव्यं वैकीर्तितं मया। रक्षोघ्नं कामदं सौम्यं सर्वसम्पदविधायकं। पुत्रदं धनदं चोग्रं शत्रुसम्पत्तिमर्दनं। स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्। एतद् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते। 40 सहस्राणि पठेत् श्रद्धात्मना नरः। एकवारं पठेन्नित्यं कवचं सिद्धिदं महत्। द्विवारं वा त्रिवारं वा पठेदायुष्यमाप्नुयात्। प्रमादेकादशादेव मावर्तन कृतात् सुधीः। वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः। यं यं चिन्तयते कामं प्राप्नोति पूरुषः। ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत्। इत्येवमुक्त्वा कवचं महर्षेस्तूष्णीं बभूवेन्दुमुखीं निरीक्ष। संहृष्टचित्तापि तदा तदीय पादौ ननामातिमुदा स्वभर्तुः। एकादशमुख हनुमत्कवचं सम्पूर्णम्। ॐ हनु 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 हनुमते नमः। एकादशमुख हनुमत्कवचं। लोपामुद्रोवाच। कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः प्रभो। यन्त्रमन्त्रादिकं सर्वं तन्मुखोदीरितं मया। दयां कुरु मयि प्राणनाथ वेदितो मुत्सहे। कवचं वायुपुत्रस्य एकादशमुखात्मनः। इत्येवं वचनं श्रुत्वा प्रियाया प्रश्रयान्वितं वक्तुं प्रचक्रमेत्र लोपामुद्रां प्रति प्रभु। अगस्त उवाच। नमस्कृत्वा रामदूतं हनुमन्तं महामतिं। ब्रह्म प्रोक्तं तु कवचं शृणु सुन्दरि सादरात्। सनन्दनाय च महाचतुराननभासितं कवचं कामदं दिव्यं रक्षाकुलनिबर्हणं। सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ॐ अस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्कवचमन्त्रस्य सनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमांश्च देवतात्र प्रकीर्तिता। छन्दो अनुष्टुप् समाख्यातं बीजं वायुसुतस्तथा। मुखात्र प्राणशक्तिश्च विनियोगः प्रकीर्तितः। सर्वकामार्थसिद्ध्यर्थे जप एव मुदीरयेत्। ह्रीं बीजशक्तिधृक् पातु शिरो मे पवनात्मजः। इति अङ्गुष्ठाभ्यां नमः। त्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः। इति तर्जनीभ्यां नमः। ॐ छं बीजरूपी करणौ मे सीताशोकविनाशनः। इति मध्यमाभ्यां नमः। ॐ बं बीजर्थश्च कण्ठं मे अक्षय क्षयकारकः। इति कनिष्ठिकाभ्यां नमः। कवचम् ॐ बं बीजकीर्तितः पातु बाहु मे चाञ्जनीषुतः। ॐ ह्रां बीजं राक्षेन्द्रस्य दर्पः पातु चोदरा। सौं बीजमयो मध्यं मे पातु लङ्काभिदायकः। ह्रीं बीजधरो गुह्यं मे पातु देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरु मे वार्धिलङ्घनः। सुग्रीव सचिवः पातु जानुनी मे मनोजवः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रो माग्नेयां क्षत्रियान्तकृत दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः। वारुण्यां दिशि मामभ्या खगभक्त्रो हरीश्वरः। वायव्यां भैरवमुखः कौबेर्यां पातु मे सदा। क्रीडास्यः पातु मां नित्यं सौम्यरूपी महाभुजः। एकादशमुखस्यैतद्। दशमुखस्यैतद् दिव्यं वै कीर्तितं मया। रक्षोघ्नं कामदं सौम्यं सर्वसम्पदविधायकं पुत्रदं धनदं चोग्रं शत्रुसम्पत्तिमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्। एतद् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते। 40 सहस्राणि पठेत् श्रद्धात्मना नरः। एकवारं पठेन्नित्यं कवचं सिद्धिदं महत्। द्विवारं वा त्रिवारं वा पठेदायुष्यमाप्नुयात्। प्रमादेकादशादेव मावर्तन कृतात् सुधीः। वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः। यं यं चिन्तयते कामं प्राप्नोति पूरुषः। ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत्। इत्येवमुक्त्वा कवचं महर्षेस्तूष्णीं बभूवेन्दुमुखीं निरीक्ष संहृष्टचित्तापि तदा तदीय पादौ ननामातिमुदा स्वभर्तुः। एकादशमुख हनुमत्कवचं सम्पूर्णम्। ॐ हनु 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 हनुमते नमः। एकादशमुख हनुमत्कवचं लोपामुद्रोवाच। कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः प्रभो। यन्त्रमन्त्रादिकं सर्वं तन्मुखोदीरितं मया। दयां कुरु मयि प्राणनाथ वेदितो मुत्सहे। कवचं वायुपुत्रस्य एकादशमुखात्मनः। इत्येवं वचनं श्रुत्वा प्रियाया प्रश्रयान्वितं वक्तुं प्रचक्रमेऽत्र लोपामुद्रां प्रति प्रभु। अगस्त उवाच। नमस्कृत्वा रामदूतं हनुमन्तं महामतिं ब्रह्म प्रोक्तं तु कवचं शृणु सुन्दरि सादरात्। सनन्दनाय च महाचतुराननभासितं कवचं कामदं दिव्यं रक्षाकुलनिबर्हणं सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ॐ अस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्कवचमन्त्रस्य सनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमांश्च देवतात्र प्रकीर्तिता। छन्दो अनुष्टुप् समाख्यातं बीजं वायुसुतस्तथा। मुखात्र प्राणशक्तिश्च विनियोगः प्रकीर्तितः। सर्वकामार्थसिद्ध्यर्थे जप एव मुदीरयेत्। फ्रें बीजशक्तिधृक् पातु शिरो मे पवनात्मजः इति अङ्गुष्ठाभ्यां नमः। त्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः इति तर्जनीभ्यां नमः। ॐ छं बीजरूपी करणौ मे सीताशोकविनाशनः इति मध्यमाभ्यां नमः। ॐ बं बीजर्थश्च कण्ठं मे अक्षय क्षयकारकः इति कनिष्ठिकाभ्यां नमः। कवचम् ॐ बं बीजकीर्तितः पातु बाहु मे चाञ्जनीषुतः। ॐ ह्रां बीजं राक्षेन्द्रस्य दर्पः पातु चोदरा। सौं बीजमयो मध्यं मे पातु लङ्काभिदायकः। ह्रीं बीजधरो गुह्यं मे पातु देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरु मे वार्धिलङ्घनः। सुग्रीव सचिवः पातु जानुनी मे मनोजवः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रो मा चाग्नेयां क्षत्रियान्तकृत। दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः। वारुण्यां दिशि मामभ्यात् खगभक्त्रो हरीश्वरः। वायव्यां भैरवमुखः कौबेर्यां पातु मे सदा। क्रीडास्यः पातु मां नित्यं सौम्यरूपी महाभुजः। एकादशमुखस्यैतद् दिव्यं वै कीर्तितं मया। रक्षोघ्नं कामदं सौम्यं सर्वसम्पदविधायकं पुत्रदं धनदं चोग्रं शत्रुसम्पत्तिमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्। एतद् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते। 40 सहस्राणि पठेत् श्रद्धात्मना नरः। एकवारं पठेन्नित्यं कवचं सिद्धिदं महत्। द्विवारं वा त्रिवारं वा पठेदायुष्यमाप्नुयात्। प्रमादेकादशादेव मावर्तन कृतात् सुधीः। वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः। यं यं चिन्तयते कामं प्राप्नोति पुरुषः। ब्रह्मोदीरितमे तद्धि तवाग्रे कथितं महत्। इत्येवमुक्त्वा कवचं महर्षेस्तूष्णीं बभूवेन्दुमुखीं निरीक्ष संहृष्ट चित्तापि तदा तदीय पादौ ननामाति मुदा स्वभर्तुः। एकादशमुख हनुमत्कवचं सम्पूर्णम्। ॐ हनु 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 हनुमते नमः। एकादशमुख हनुमत्कवचं लोपामुद्रोवाच। कुम्भोद्भव दया सिन्धो श्रुतं हनुमतः प्रभो यन्त्रमन्त्रादिकं सर्वं तन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितो मुत्सहे। कवचं वायुपुत्रस्य एकादशमुखात्मनः। इत्येवं वचनं श्रुत्वा प्रियाया प्रश्रयान्वितं वक्तुं प्रचक्रमेत्र लोपामुद्रां प्रति प्रभु। अगस्त उवाच नमस्कृत्वा रामदूतं हनुमन्तं महामतिं ब्रह्म प्रोक्तं तु कवचं शृणु सुन्दरि सादरात्। सनन्दनाय च महाचतुरानन भासितं कवचं कामदं दिव्यं रक्षाकुलनिबर्हणं सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ॐ अस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्कवचमन्त्रस्य सनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमांश्च देवतात्र प्रकीर्तिता। छन्दो अनुष्टुप् समाख्यातं बीजं वायुसुतस्तथा मुखात्र प्राणशक्तिश्च विनियोगः प्रकीर्तितः। सर्वकामार्थसिद्ध्यर्थे जप एव मुदीरये। ह्रीं बीजशक्तिधृक् पातु शिरो मे पवनात्मजः इति अङ्गुष्ठाभ्यां नमः। क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः इति तर्जनीभ्यां नमः। ॐ छं बीजरूपी करणौ मे सीताशोकविनाशनः इति मध्यमाभ्यां नमः। ॐ बं बीजर्थश्च कण्ठं मे अक्षय क्षयकारकः इति कनिष्ठिकाभ्यां नमः। कवचम् ॐ बं बीजकीर्तितः पातु बाहु मे चाञ्जनीषुतः। ॐ ह्रां बीजं राक्षेन्द्रस्य दर्पः पातु चोदरा। सौं बीजमयो मध्यं मे पातु लङ्काभिदायकः। ह्रीं बीजधरो गुह्यं मे पातु देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरु मे वार्धिलङ्घनः। सुग्रीव सचिवः पातु जानुनी मे मनोजवः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रो मा चाग्नेयां क्षत्रियान्तकृत। दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः। वारुण्यां दिशि मामभ्यात् खगवक्त्रो हरीश्वरः। वायव्यां भैरवमुखः कौबेर्यां पातु मे सदा। क्रीडास्यः पातु मां नित्यं सौम्यरूपी महाभुजः। एकादशमुखस्यैतद् दिव्यं वै कीर्तितं मया। रक्षोघ्नं कामदं सौम्यं सर्वसम्पदविधायकं पुत्रदं धनदं चोग्रं शत्रुसम्पत्तिमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्। एतद् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते। 40 सहस्राणि पठेत् श्रद्धात्मना नरः। एकवारं पठेन्नित्यं कवचं सिद्धिदं महत्। द्विवारं वा त्रिवारं वा पठेदायुष्यमाप्नुयात्। प्रमादेकादशादेव मावर्तन कृतात् सुधीः। वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः। यं यं चिन्तयते कामं प्राप्नोति पुरुषः। ब्रह्मोदीरितमे तद्धि तवाग्रे कथितं महत्। इत्येवमुक्त्वा कवचं महर्षेस्तूष्णीं बभूवेन्दुमुखीं निरीक्ष संहृष्ट चित्तापि तदा तदीय पादौ ननामाति मुदा स्वभर्तुः। एकादशमुख हनुमत्कवचं सम्पूर्णम्। ॐ हनु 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 हनुमते नमः। एकादशमुख हनुमत्कवचं लोपामुद्रोवाच। उवाच। कुम्भोद्भव दया सिन्धो श्रुतं हनुमतः प्रभो यन्त्रमन्त्रादिकं सर्वं तन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितो मुत्सहे कवचं वायुपुत्रस्य एकादशमुखात्मनः। इत्येवं वचनं श्रुत्वा प्रियाया प्रश्रयान्वितं वक्तुं प्रचक्रमेत्र लोपामुद्रां प्रति प्रभु। अगस्त उवाच। नमस्कृत्वा रामदूतं हनुमन्तं महामतिं ब्रह्म प्रोक्तं तु कवचं शृणु सुन्दरि सादरात्। सनन्दनाय च महाचतुरानन भासितं कवचं कामदं दिव्यं रक्षाकुलनिबर्हणं सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ॐ अस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्कवच मन्त्रस्य सनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमांश्च देवतात्र प्रकीर्तिता। छन्दो अनुष्टुप् समाख्यातं बीजं वायुसुतस्तथा मुखात्र प्राणशक्तिश्च विनियोगः प्रकीर्तितः। सर्वकामार्थसिद्ध्यर्थे जप एव मुदीरये। स्फ्रें बीजशक्तिधृक् पातु शिरो मे पवनात्मजः इति अङ्गुष्ठाभ्यां नमः। क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः इति तर्जनीभ्यां नमः। ॐ छं बीजरूपी करणौ मे सीताशोकविनाशनः इति मध्यमाभ्यां नमः। ॐ बं बीजर्थश्च कण्ठं मे अक्षय क्षयकारकः इति कनिष्ठिकाभ्यां नमः। कवचम् ॐ बं बीजकीर्तितः पातु बाहु मे चाञ्जनीषुतः। ॐ ह्रां बीजं राक्षेन्द्रस्य दर्पः पातु चोदरा। सौं बीजमयो मध्यं मे पातु लङ्काभिदायकः। ह्रीं बीजधरो गुह्यं मे पातु देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरु मे वार्धिलङ्घनः। सुग्रीव सचिवः पातु जानुनी मे मनोजवः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रो मा चाग्नेयां क्षत्रियान्तकृत। दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः। वारुण्यां दिशि मामभ्यात् खगभक्त्रो हरीश्वरः। वायव्यां भैरवमुखः कौबेर्यां पातु मे सदा। क्रीडास्यः पातु मां नित्यं सौम्यरूपी महाभुजः। एकादशमुखस्यैतद् दिव्यं वै कीर्तितं मया। रक्षोघ्नं कामदं सौम्यं सर्वसम्पदविधायकं पुत्रदं धनदं चोग्रं शत्रुसम्पत्तिमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्। एतद् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते। 40 सहस्राणि पठेत् श्रद्धात्मना नरः। एकवारं पठेन्नित्यं कवचं सिद्धिदं महत्। द्विवारं वा त्रिवारं वा पठेदायुष्यमाप्नुयात्। प्रमादेकादशादेव मावर्तन कृतात् सुधीः। वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः। यं यं चिन्तयते कामं प्राप्नोति पूरुषः। ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत्। इत्येवमुक्त्वा कवचं महर्षेस्तूष्णी बभूवेन्दुमुखीं निरीक्ष। संहृष्टचित्तापि तदा तदीय पादौ ननामाति मुदा स्वभर्तुः। एकादशमुख हनुमत्कवचं सम्पूर्णम्। ॐ हनु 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 हनुमते नमः।